Chapter 14 Vivah Sanskaraha Introduction. The tradition of 16 ceremonies, that is sanskaras, are very popular and common in the ancient lifestyle of India. It is a belief that everyone is equipped with some qualities from his or her birth, and those qualities from birth must be preserved. Along with those, many other qualities must be inculcated in a person. As a plan or a scheme for that 16 sanskaras were made publicly popular. Out of those sanskaras, only some have remained popular at large, while some are restricted to some families. Out of the sanskaras which are practiced by people marriage, that is sanskara, ceremony tops the list. Many rituals are to be performed in the marriage ceremony. The basis of the rituals to be performed in the marriage ceremony is the Kalpasutra. The Kalpasastra is one of the famous Sikh Shastras known as Vedangas in Vedic literature. This Kalpasutra is divided into 4 parts, namely Dharma Sutra, Strota Sutras, Gruhya Sutras, and Shulva Sutras. Rites of marriage, etc. are mostly decided on the basis of Gruhya Sutra. Parikrama and Saptapati are the important rituals in the marriage rites. The objective of this lesson is to familiarize, that is, the learners with the preachings of both the rites through the conversation between the host and the Purohit, that is Brahmin, and also to teach the art of conversation in Sanskrit. In the rite of Pradakshina, Mangla Fera, sometimes the bridegroom leads and then the bride leads, while walking 7 steps around the fire, that is altar. This rite suggests that in some of the household duties, the bridegroom must play a leading role and in some the bride must play. While in the ritual of Saptapadi, both the bride and the bridegroom have to walk together. The message conveyed here is that in some household duties both should work hand in hand, without leaving one behind, that is, without changing the pace of work and direction. Thus, both these rituals impart very important lesson in observing and maintaining balance in family life. यजमानः विवाहे संस्कारे विविधाः विधयो भवन्ति तत्र प्रदक्षिणाज्ञा प्रसिद्धो विधिरेकः किं नाम प्रदक्षिणा इति पुरोहितः सामान्यतः प्रदक्षिणा शब्दः कमपि पदार्थं परितः भ्रमणं सूचयति परन्तु विवाह संस्काराद्यो प्रदक्षिणा शब्देन एका विशिष्ट क्रिया स्मृतिपथमायाति यजमानः का सा विशिष्ट क्रिया पुरोहितः विवाह संस्कारावसरे वधूवरः यज्ञाग्निं परितः चतुर्वारं प्ररिकामतः इयं क्रिया लोके प्रदक्षिणा इति नाम्ना प्रसिद्धा अस्ति यजमानः प्रदक्षिणायाः अवसरे वधूवरो सहैव चलतः अथवा अनुक्रमेण चलतः पुरोहितः प्रायः तिसृषु प्रदक्षिणासु कन्यां प्रथम चलति तदनु वरः चलति ततः अन्तिमायां प्रदक्षिणां वरं प्रथम चलति तदनु कन्या यजमानः अनुक्रमेण प्रचलने किं प्रयोजनम् पुरोहितः एवं हि मन्यते यत गृहस्थाश्रमस्य नानाविधानि कार्याणि सुशीलायाः स्वजनशालिन्याः धर्मपत्न्याः मार्गदर्शने सम्मतानि भवन्ति अतः एतादृशे क्रमे तेषु कार्येषु कन्यायाः नेतृत्वं स्यात् वरश्च तस्याः अनुकरणं कुर्यात् इत्येवं कर्तव्यमेकं सूचितं भवति जीवनस्य परार्थे पुरुषस्य मार्गदर्शनमपेक्षितम् भवतीति चतुर्थयां प्रदक्षिणां वरम् अग्रिमो भवति अर्थात् तत्र वरस्य नेतृत्वं स्यात् कन्या च तस्य अनुकरणं कुर्यात् इत्येवम् अपरं कर्तव्यमेकं सूचितं भवति यजमानः भगवन् मया एतत् श्रुतं यत धर्म अर्थ काम मोक्षाः चतुर्विध पुरुषार्थाः सन्ति तेषु प्रारम्भिकेषु 3 कन्यायाः
नेतृत्वं भवति चतुर्थे च मोक्षनामके पुरुषार्थे वर्ष्य इति। पुरोहितः आम् एतद् अपि सत्यमस्ति। यजमानः केचन कथयन्ति यत् प्रदक्षिणाः सप्त भवन्तीति। पुरोहितः विवाह संस्कारे प्रदक्षिणाः तु चतस्तन् एव भवन्ति। सप्तसङ्ख्या तु सप्तपदी नामकेन एकेन अन्येय विधिना चः सम्बद्धा अस्ति। यजमानः किमिदं सप्तपदीति? पुरोहित सप्तनाम पदानां समाहारः सप्तपदी। इयं सप्तपदी वैदिकस्य विवाहविधेः आत्मा। यजमानः अस्मिन् विद्यो किं भवति? पुरोहितः अस्मिन् विद्यो वधूवरौ जगद्व्यापकस्य ईश्वरस्य देवतानां प्रतिनिधिरूपस्य अग्नेः समाजस्य च समक्षम् एकस्य दिशायां सामान्या गत्या सहभावेन च सप्तपदानि चलतः। यजमानः अस्यां किं तात्पर्यम्? पुरोहितः विवाहेन विविधा वधो वरस्य च आत्मनो ऐक्यं साध्यते। अर्थात् शरीरेण भिन्नो अपि वधूवरो आत्मना एकत्वं भजतः। आत्मनः ऐक्यत्वात् उभयोः गमनस्य दिशा गतिच्छ सर्वत्र समानतां भजतः। दिशायाः समानता अर्थात् विचारस्य एकता, गतेः समानता अर्थात् उद्योगे समानं सहभागित्वम्। वधूवरो यदा समानमेव विचारयतः समानं च उद्योगं कुरुतः तदा तो गृहस्थाश्रमस्य लक्ष्यमवश्यमेव प्राप्नुतः। यजमानः गृहस्थाश्रमस्य किं लक्ष्यम्? पुरोहितः सप्तपद्यां यानि सप्तपदानि सन्ति तानि एकैकं लक्ष्यं सूचयन्ति। इमं विधिं कुर्वन् वर वधूश्च यस्य मनस्त्र उच्चारणं कुरुतः तत्र इमानि सप्तलक्ष्यानि सूचितानि सन्ति। 1. अन्नद्वेष्वयार्य 2. बलाय 3. धनादीनाम् उन्नयते 4. सुखाय 5. सहायकानां पशूनां प्राप्यते 6. ऋतुभ्यः अर्थात् ऋतूना सुखानुभवाय 7. सर्वप्राणिनां मित्रता भवेदिति च सप्तलक्ष्यानि निर्धारितानि सन्ति। यजमानः सम्यक् प्रबोधितः अहं भवते नमो नमः। पुरोहितः स्वस्ति भवते सत्याः सन्तु यजमानस्य कामाः।